श्री गुरुभ्यो नमः हरि ओम। श्री हयग्रीवाष्टोत्तर शतनाम स्तोत्रम्। शृण्वन्तु ऋषयः सर्वे हयस्याष्टोत्तरम् शतम्। हयग्रीवो महाविष्णुः केशवो मधुसूदनः गोविन्दपुण्डरीकाक्षो विष्णुर्विश्वम्बरो हरिः आदित्यः सर्ववागीशः सर्वाधारसनातनः निराधारो निराकारो निरीशो निरुपद्रवः निरञ्जनो निष्कलङ्को नित्यतृप्तो निरामयः चिदानन्दमयः साक्षी शरण्यः सर्वदायकः श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः भेदोद्धर्ता वेद निर्भेद वेद्य प्रभुत्तम पूर्ण पूरयिता पुण्य पुण्य कीर्ति परात्परः परमात्मा परं ज्योति परेश पारग परः सर्ववेदात्मको विद्वान् भेद भेदांत पारगः सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत् अक्षमाला ज्ञानमुद्रा युक्तहस्तो वरप्रदः पुराणपुरुषश्रेष्ठः शरण्यः परमेश्वरः शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः जन्ममृत्युहरो जीवो जयदो जाड्यनाशनः जप प्रियो जपस्तुत्य जापक प्रिय कृत् प्रभुः विमल विश्वरूपश्च विश्वघोप्ता विधिस्तुतः विधीन्द्र शिव संस्तुत्य शांति दक्षांति पारगः श्रेय प्रद श्रुतिमय श्रेय सांपतिरीश्वरः अच्युतोऽनन्त रूपश्च प्राणद पृथिवीपतिः अव्यक्तोऽव्यक्तरूपश्च सर्वसाक्षीतमोहरः अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः ज्ञानदो वक्पथिर्योगी योगीशः सर्वकामदः महायोगी महामौनी मौनीशः श्रेयसाम्पतिः हंसः परमहंसश्च विश्वघोप्ता विराट्स्वराट् शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः आदिमध्यान्तरहितः सर्वभागीश्वरेश्वरः नाम्नामष्टोत्तरशतम् हयग्रीवस्य यः पठेत् वेदवेदान्गभेदान्तशास्त्राणाम् पारगः कविः वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः महदैश्वर्यमासाद्य खलत्राणि च पुत्रकान् अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत् इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। हरिः ओम् तत्सत्।